सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवत महापुराणं 4வது स्कन्दं முதல் अध्यायं मैत्रेय उवाच मनोस्तु शतरूपायां तिस्रः कन्याश्च जज्ञिरे आकूतिर्देवहूतिश्च प्रसूतिरिति विश्रुताः आकूतिं रुचये प्रादाद् अपि भ्रातृमतिं नृपः पुत्रिका धर्ममाश्रित्य शतरूपानुमोदितः प्रजापतिः स भगवान् रुचिस्तस्यामजीजनत् मिथुनं ब्रह्मवर्चस्वी परमेन समाधिना यस्तयोः पुरुषः साक्षाद् विष्णुर्यज्ञस्वरूपदृक् या स्त्री सा दक्षिणा भूतेः अंशभूतानपायिनी आनिन्ये स्वगृहं पुत्र्याः पुत्रं विततरोचिषं स्वायम्भुवो मुधा युक्तो रुचिर्जग्राह दक्षिणां तां कामयानां भगवान् उवाह यजुषां पतिः तुष्टायां तोषमापन्नो अजनयद् द्वादशात्मजात् तोषः प्रतोषः सन्तोषो भद्रशान्तिरिढस्पतिः इद्मः कविर्विभुः स्वह्नः सुदेवो रोचनो द्विषट् तुषिता नाम ते देवाः आसन् स्वायम्भुवान्तरे मरीचिमिश्रा ऋषयो यज्ञस्तुरघनेश्वरः प्रियव्रतोत्तानपादौ मनुपुत्रौ महौजसौ तत्पुत्रपौत्रणप्तॄणाम् अनुवृत्तं तदन्तरं देवहूतिम् अधात्तात कर्धमायात्मजां मनुः तत्सम्बन्धी श्रुतप्रायं भवता गदथो मम दक्षाय ब्रह्मपुत्राय प्रसूतिं भगवान् मनुः प्रायच्छद्यत्कृतः सर्गः त्रिलोक्यां विततो महान् याः कर्धमसुताः प्रोक्ता नवब्रह्मर्षिपत्नयः तासां प्रसूतिप्रसवं प्रोच्यमानं निबोध मे पत्नी मरीचेस्तु कला सुषवे कर्धमात्मजा कश्यपं पूर्णिमानं च ययोरापूरितं जगत् पूर्णिमासूतविरजं विश्वघं च परन्तप देवकुल्यां हरेः पाद शौचाध्याभूत्सरिद्धिवः अत्रेहे पत्न्यानसूया त्रीन् जज्ञेषु यशसस्तुतान् दत्तं दुर्वाससं सोमम् आत्मीश ब्रह्मसम्भवान् विदुर उवाच अत्रेर्गृहे सुरश्रेष्ठाः स्थित्युत्पत्न्यन्त हेतवः किञ्चित् चिकीर्षवो जाता ये तथाख्याहि मे गुरो मैत्रेय उवाच ब्रह्मणा नोदितसृष्टो अत्रिर्ब्रह्मविदां वरः सह पत्न्यायया वृक्षं कुलाद्रिं तपसि स्थितः तस्मिन् प्रसूनस्तबक पलाशाशोककानने वार्भिः स्रवद्भिरुद्गुष्टे निर्विन्यायाः समन्ततः प्राणायामेन संयम्य मनोवर्षशतं मुनिः अतिष्ठदि एकपादेन निर्द्वन्द्वो अनिलभोजनः शरणं तं प्रपद्येऽहं ययेव जगदीश्वरः प्रजामात्मसमां मह्यं प्रयच्छद्विति चिन्तयन् तप्यमानं त्रिभुवनं प्राणायामैदसाग्निना निर्गतेन मुनेर्मूर्ध्नः समीक्ष्य प्रभवस्त्रयः अप्सरो मुनिगन्धर्व सिद्धविद्याधरोरगैः वितायमानयशसः तदाश्रमपदं ययुः
तत्प्रादुर्भावसंयोग विद्योत्थितमना मुनिः उत्तिष्ठन् एकपादेन दधर्ष विबुदर्शभान् प्रणम्य दण्डवद्भूमौ उपतस्ते अर्हणाञ्जलिः वृषहंस सुपर्णस्तान् स्वैश्चिह्नैश्च चिह्नितान् कृपावलोकेन हसद् वदनेनोपलम्बितान् तद्रोच्चिषा प्रतिहते निमील्य मुनिरक्षिणी चेतस्तत्प्रवणं युञ्जन् अस्तावित्संहताञ्जलिः श्लक्ष्णया सूक्तया वाचा सर्वलोकगरीयसः अत्रिरुवाच विश्वोद्भवस्थितिलयेषु विभज्यमानैः मायागुणैरनुयुगं विगृहीतदेहाः ते ब्रह्मविष्णुगिरिशाः प्रणतोऽस्म्यहं वः तेभ्यः क एव भवताम् इहोपहूतः एको मयेह भगवान् विबुधप्रधानः चित्तीकृतः प्रजननाय कथं नु यूयम् अत्रागतास्तनुभृतां मनसोऽपि दूरा ब्रूत प्रसीदत महानिह विस्मयो मे मैत्रेयोवाच इति तस्य वच श्रुत्वा त्रयस्ते विबुदर्शभाः प्रत्याहुश्लक्ष्णया वाचा प्रहस्य तं ऋषिं प्रभो देवाऊचुः यत कृतस्ते सङ्कल्पो भाव्यं तेनैव नान्यता सत्सङ्कल्पस्य ते ब्रह्मन् यद्वै ध्यायति ते वयम् अतास्मदंशभूतास्ते आत्मजालोकविश्रुताः भवितारोऽङ्गभद्रं ते विस्रप्स्यन्ति च ते यशः एवं कामवरं दत्त्वा प्रतिजग्मुः सुरेश्वराः सभाजितास्तयोस्तम्यग् दम्पत्योर्मिषतोस्ततः स्तोमो भूद्ब्रह्मणो अंशेन दतो विष्णोस्तु योगवित् दुर्वासाः शङ्करस्यांशो निबोधाङ्गिरसः प्रजाः श्रद्धा त्वङ्गिरसः पत्नी चतस्रो सूतकन्यकाः सिनीवाली कुहूराका चतुर्ध्यनुमतिस्तथा तत्पुत्रावपरावास्तां यातो स्वारोचिषेऽन्तरे उत्तत्यो भगवान् साक्षात् ब्रह्मिष्टश्च बृहस्पतिः पुलस्त्यो अजनयत् पत्न्याम् अगस्त्यं च हविर्भुवि स्तोन्यजन्मनि दह्राग्निः विश्रवाश्च महातपाः तस्य यक्षपतिर्देवः कुबेरस्विडविढासुतः रावणः कुम्भकर्णश्च तथान्यस्यां विभीषणः पुलहस्य गतिर्भार्या रीनसूतसती सुतान् कर्मश्रेष्ठं वरीयांसं सहिष्णुं च महामते क्रतोरपि क्रिया भार्या वालकिल्यानसूयत ऋषीन् षष्टिसहस्राणि ज्वलतो ब्रह्म तेजसा ऊर्जायां जग्निरे पुत्रा वसिष्ठस्य परन्तप चित्रकेतुप्रधानास्ते सप्तब्रह्मर्षयो मलाः चित्रकेतु सुरोचिश्च विरजामित्र एव च उल्बनो वसुबृध्यानो द्युमान् शक्याधयोऽपरे चित्तिस्त्वाधर्वणपत्नी लेभे पुत्रं धृतव्रतं दद्यञ्जमश्वशिरसं भृगोर्वंशं निबोध मे भृगुः ख्यात्यां महाभागः पत्न्यां पुत्रान् अजीजनत् दातारं च विधातारं श्रियं च भगवत्पराम् आयतिं नियतिं चैव
सुते मेरुस्तयोरदात् ताभ्यां तयोरभवतां मृकण्डः प्राण एव च मार्कण्डेयो मृकण्डस्य प्राणाद्वेदशिरामुनिः कविश्च भार्गवो यस्य भगवान् उशना सुतः तयेते मुनयः क्षत्तः लोकान् सर्गैरभावयन् येष कर्दमदौहित्र सन्तानः कथितस्तव शृण्वतः श्रद्दधानस्य सद्यः पापहरः परः प्रसूतिं मानवीं दक्ष उपयेमे यजात्मजः तस्यां ससर्ज दुहितृः षोडशामललोचनाः त्रयोदशाधाद् धर्माय तथैकामग्नये विभुः पितृभ्य एकां युक्तेभ्यो भवायैकां भवच्चिधे श्रद्धा मैत्री दया शान्तिः तुष्टिः पुष्टिः क्रियोन्नतिः बुद्धिर्मेधा तितिक्षा ह्रीः मूर्तिर्धर्मस्य पत्नयः श्रद्धा सूत शुभं मैत्री प्रसादम् अभयं दया शान्तिः सुखं मुदं तुष्टिः स्मयं पुष्टिरसूयत योगं क्रियोन्नतिर्दर्पम् अर्थं बुद्धिरसूयत मेधा स्मृतिं तितिक्षातु क्षेमं ह्रीः प्रश्रयं सुतं मूर्तिः सर्वगुणोत्पत्तिः नरनारायणा वृषी ययोर्जन्मन्यधो विश्वम् अभ्यनन्तत्सु निर्वृतं मनांसि ककुभो वाताः प्रसीदुः सरितोद्रयः दिव्यवाद्यन्ततूर्यानि पेतुः कुसुमवृष्टयः मुनयस्तुष्टुवुस्तुष्टा जगोर्गन्धर्वकिन्नराः नृत्यन्ति स्म स्त्रियो देव्यः आसीत् परममङ्गलं देवा ब्रह्मादयः सर्वे उपतस्तोरभीष्टवैः देवाऊचुः यो मायया विरचितं निजयात्मनीधं के रूपभेदं इव तत्प्रतिचक्षणाय एतेन धर्मसदने ऋषिमूर्तिनाद्य प्रादोश्चकार पुरुषाय नमः परस्मै सोऽयं स्थितिव्यतिकरोपशमाय सृष्टान् सत्त्वेन नः सुरगणान् अनुमेय तत्त्वः दृश्यादप्रकरुणेन विलोकनेन यच्छ्रीनिकेतममलं क्षिपतारविन्दम् एवं सुरगणैस्तात भगवन्तावभिष्टुतौ लब्धावलोकैर्ययतुः अर्चितो गन्धमादनं ताविमौ वै भगवतो हरेरंशाविहागतौ भारव्ययाय च भुवः कृष्णौ यदुकुरुद्वहौ स्वाहाभिमानिनश्चाग्नेः आत्मजां स्त्रीन जीजनते पावकं पवमानं च शुचिं च हुतभोजनं तेभ्योऽग्नयः समभवन् 40 च तयैवैकोनपञ्चाशत् साकं पितृपितामहैः वैतानिके कर्मणीयते नामभिर्ब्रह्मवादिभिः आग्नेय इष्टयो यज्ञे निरूप्यन्ते अग्नयस्तु ते अग्निष्माता बर्हिषतः सोम्याः पितराज्यपाः साग्नयो अनग्नयस्तेषां पत्नी दाक्षायणी स्वधा तेभ्यो दधार कन्ये द्वे वयुनां धारिणीं स्वधां
उभे ते ब्रह्मवादिन्यौ ज्ञानविज्ञानपारगे भवस्य पत्नी तु सती भवं देवमनुव्रता आत्मनस्तदृशं पुत्रं न लेभे गुणशीलतः पितर्यप्रतिरूपे स्वे भवायानाघसेरुषा अप्रौढैवात्मनात्मानम् अजहाद्योः संयुता। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे विदुरमैत्रेयसंवादे प्रथमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।